श्रीशनिकवचं श्रीब्रह्मोवाच शृणुध्वामृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरीदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धः कण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत्कवचं दिव्यं शौर्यैर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। ॐ समन्त्रकं श्रीगणपतिस्तोत्रम् नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः स्मरणाद्यस्य ते विघ्नान् न तिष्ठन्ति कदाचन देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः त्यक्त्वा त्वामिह कः कार्यसिद्धिं जन्तुर्गमिष्यति सत्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः चरणस्मरणात्तेऽपि ब्रह्माद्यायशस्विनः परापरब्रह्मदाता सुराणां त्वं सुरो यतः सन्मतिं देहि मे ब्रह्मपते ब्रह्मसमीडित उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि कृतं वाहनमाकुस्ते कारणं त्वत्र वेदनो इयं महेशते लीला नपस्पर्शयतो मतिः त्वां न हेरम्बकुत्रापि परतन्त्रत्वमीशते सत्वं कवीनां च कविर्देव आद्यो गणेश्वरः अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु त्वमेकदन्तविघ्नेश देव शृण्वरभकोक्तिवत् सत्कवीनां मध्य एव नैकान्वसमकविं कुरु श्रीविनायकते दृष्ट्या कोऽपि नूनं भवेत् कविः तं त्वामुपाश्रुतं नौमि सन्मतिप्रदकामद ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे न नमस्य विधिं जाने त्वं प्रसीदाद्य कैवलं न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः ज्ञाता मदान्यते स्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धर प्रणामं कुरुवेतोनेन सदानन्दप्रसीद मे शृणुध्वामृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरीदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः
नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धः कण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः स्मरणाद्यस्य ते विघ्नान् न तिष्ठन्ति कदाचन देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः त्यक्त्वा त्वामिह कः कार्यसिद्धिं जन्तुर्गमिष्यति सत्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः चरणस्मरणात्तेऽपि ब्रह्माद्यायशस्विनः परापरब्रह्मदाता सुराणां त्वं सुरो यतः सन्मतिं देहि मे ब्रह्मपते ब्रह्मसमीडित उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि कृतं वाहनमाकुस्ते कारणं त्वत्र वेदनो इयं महेशते लीला नपस्पर्शयतो मतिः त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते सत्वं कवीनां च कविर्देव आद्यो गणेश्वरः अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु त्वमेकदन्त विघ्नेश देव शृण्वरभकोक्तिवत् सत्कवीनां मध्य एव नैकान्वसमकविं कुरु श्रीविनायकते दृष्ट्या कोऽपि नूनं भवेत् कविः तं त्वामुपाश्रुतं नौमि सन्मतिप्रदकामद ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे न नमस्य विधिं जाने त्वं प्रसीदाद्य कैवलं न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः ज्ञाता मदान्यते स्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवं च तेनीशः प्रसीद कृपयोद्धर प्रणामं कुरु वेतोनेन सदानन्द प्रसीद मे।